விஷ்ணு சகஸ்ரநாமம் ஆனந்தோ ஸ்லோகத்தை பாராயணம் செய்வதன் பலன் ஸ்லோகம் ஐம்பத்தி ஆறு ஆனந்தோ நந்தனோ நந்த சத்ய தர்மா திரிவிக்ரமஹ பலன் இந்த ஸ்லோகத்தை பாராயணம் செய்வதால் ஆனந்தமாக இருக்கலாம் முழுமையான அல்லது பூரணமான மனிதராக வாழலாம் தர்மத்தை கடைபிடிக்கும் மனிதராக திகழலாம் இந்த ஸ்லோகத்தின் பொருள் ஆனந்தோ பகவான் விஷ்ணு ஆனந்தமே வடிவானவர் நந்தனோ ஆனந்தம் அளிப்பவர் நந்தக எல்லாம் நிரம்பியிருப்பவர் அதாவது முழுமையாக பூரணமாக இருப்பவர் சத்திய தர்மா தர்மத்தை உண்மையுடன் நடத்தி செல்பவர் திரிவிக்ரமா வாமன அவதாரத்தில் மூ உலகங்களையும் அலந்தவர் நம் வாழ்வில் ஆனந்தமாக இருக்க பூரணமாக வாழ தர்மத்தைக் கடைபிடிக்க இந்த ஸ்லோகத்தை பாராயணம் செய்யலாம் ஆனந்தோ நந்தனோ நந்த சத்ய தர்மா திரிவிக்ரமஹ ஆனந்தோ நந்தனோ நந்த சத்ய தர்மா திரிவிக்ரம ஆனந்தோ நந்தனோ நந்த சத்ய தர்மா திரிவிக்ரமஹ आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो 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 नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो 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 नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो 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 नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो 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 नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नंद सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः